शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। अस्माभिः इदानीं पञ्चदशाध्यायः पठनीयः। गतकक्षायां अ, चतुर्दशाध्यायस्य उपसंहारः अथवा सिंहावलोकनं कृतम् अस्माभिः। उपसंहारः कृतः। एवम् अत्र पञ्चदशाध्यायः इदानीम् आरब्धव्यः। पञ्चदशाध्यायस्य नाम किम् इत्युक्ते पुरुषोत्तमप्राप्तियोगः इति। पुरुषोत्तमप्राप्तिरेव योगः इति। पुरुषोत्तमः इति कः? पुरुषोत्तमः कश्चित् पुरुषः अस्ति, अनेके पुरुषाः सन्ति, परन्तु तेषु पुरुषोत्तमः कः इति अत्र प्रश्नः। अत्र पुरुषोत्तमः इत्युक्ते वयं पुरुष इति शब्दस्य अर्थं ज्ञातवन्तः। पुरुषशब्दस्य अर्थः कः? पुरिशेते इति पुरुषः इति। पुरुषः पुरिशेते सर्वेषु उपाधि सर्वासु उपाधिषु सर्वेषु देहेन्द्रियादिसङ्घातेषु चैतन्यरूपेण वर्तते इति। चैतन्यरूपेण वर्तते। उत्तमः पुरुषः इत्युक्ते तत्र परमात्मा इत्यपि अर्थः आसीत्। एवमेव जीवः इत्यपि, जीवः अपि पुरुषः एव। तत्रापि किम्? अन्तःकरणेनावच्छिन्नं चैतन्यं जीवः, अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति सूत्रं वर्तते, इति वाक्यं वर्तते खलु। अन्तःकरणावच्छिन्नं चैतन्यं सर्वाणि भूतानि सन्ति। भूतानि इत्युक्ते सर्वे प्राणिनः सन्ति। प्राणिनः इत्युक्ते पिपीलिकायाः आरभ्य हिरण्यगर्भ ब्रह्मपर्यन्तं सर्वे प्राणिनः सन्ति। तेषु सर्वेषु प्राणिषु अन्तःकरणमिति वर्तते खलु। अन्तःकरणं कथं प्रवर्तते कार्येषु इत्युक्ते चैतन्यस्य प्रतिफलनादेव अन्तःकरणं कार्यं करोति। यदि चैतन्यं न भवति चेत् अन्तःकरणं किमपि न कर्तुं शक्यते। अन्तःकरणम् इत्युक्ते तूष्णीं जडमेव। अत एव प्रारम्भदशायां पुरुषः इत्युक्ते किं? जीवः इति। जीवः इत्युक्ते न केवलं मनुष्यः, अपि तु मशकादारभ्य पिपीलिकायाः आरभ्य सर्वे प्राणिनः जीवाः एव। एतेषां जीवानां सर्वेषामपि नियन्ता कश्चित् वर्तते इति वयं शृणुमः खलु। वयं भावयामः, कः सः नियन्ता इत्युक्ते तेषां सर्वेषाम् उत्पत्तिकारणं किमित्युक्ते ईश्वरः इति। तदेव वेदान्तशास्त्रे अव्यक्तम् इत्यपि वदामः। मायावच्छिन्नं चैतन्यम् इति। शुद्धचैतन्यम् इत्युक्ते निर्गुणं ब्रह्म। निर्गुणं ब्रह्म इति परब्रह्म इति वदामः। परं ब्रह्म निर्गुणं ब्रह्म इति वदामः। तत् उपाधिशून्यम्, अर्थात् निरुपाधिकं चैतन्यं। यत् निरुपाधिकं चैतन्यं वर्तते तदेव ब्रह्म इति वदामः। माया उपाधि यदा भवति, माया यदा उपाधिः भवति, मायायां प्रतिबिम्बितं चैतन्यम् अथवा मायावच्छिन्नं चैतन्यम् इति वदामः। किं तत् इत्युक्ते ईश्वर इति शब्देन ज्ञायते। ईश्वरः, मायावच्छिन्नं चैतन्यम् ईश्वरः इति। ईश्वरः इत्युक्ते जीवदृष्ट्या ईश्वरमेव वयं हिरण्यगर्भ इति वदामः। तत्र ईश्वरदृष्ट्या ईश्वरः इति वदामः, परन्तु तस्मादेव सर्वाणि भूतानि उत्पन्नानि। तदेव साङ्ख्यशास्त्रे महत् इत्यपि उच्यते। महत् इति किं तत्? प्रकृतेर्महान् महतो अहङ्कारः इति उक्तं खलु। महत् इत्युक्ते हिरण्यगर्भब्रह्म इति। तत् किम्? अव्यक्तम् इत्युक्ते ईश्वरः इति। किञ्चिदिव किञ्चित् भेद इव दृश्यते तत्र। मायावच्छिन्नं चैतन्यम् ईश्वरः इति अव्यक्तमिति। तत्र एव प्रथमो जीवः इति वयं पश्यामः चेत् हिरण्यगर्भः इति शब्दः वर्तते। एवं प्रकृतेः इत्युक्ते माया वेदान्तशास्त्र परिभाषायां ततः अव्यक्तात् प्रकृतेर्महान्, महान् इत्युक्ते महत् हिरण्यगर्भब्रह्म। ततः महतो अहङ्कारः इति। प्रथमम् अहङ्कार, अहम् इति शब्दः इति भावना। अनन्तरं च पञ्चतन्मात्रेभ्यः स्थूलभूतानि सर्वे प्राणिनः सर्वे उत्पद्यन्ते इति। एवं प्रथमस्तरे जीवः वर्तते, तस्य नियन्ता ईश्वरः वर्तते।
तस्यापि कारणं किम् इत्युक्ते शुद्धब्रह्मैव शुद्धपरमात्मैव कारणं तस्य परमात्मनः नाम एव पुरुषोत्तमः इत्यस्मिन् अध्याये पुरुषोत्तमः एव अस्माभिः ज्ञातव्यः खलु ब्रह्मज्ञानमिति वदामः ब्रह्मज्ञानम् इत्युक्ते किं तत् इत्युक्ते तस्य पुरुषोत्तमस्य ज्ञानमेव ब्रह्मज्ञानमिति जीवः इति वर्तते अत्यन्तं किं लोवर् इति निकृष्टदशायां तस्य निकृष्टदशा इत्यपि न वक्तुं शक्यते कस्मात् कारणात् इत्युक्ते जीवः अपि ब्रह्मैव एव खलु जीवः अपि यदि सः जानाति आत्मतत्त्वं जानाति चेत् सोऽपि ब्रह्मैव अतः अत्र जीवः इति प्रथमं तस्य कारणम् ईश्वरः इति ईश्वरस्यापि कारणं किम् इत्युक्ते निर्गुणं ब्रह्म इति निर्गुणं ब्रह्म एव पुरुषोत्तमः इति अस्माभिः प्रथमं ज्ञातव्यः जडप्रपञ्च जडप्रपञ्चस्य सृष्टिः अपि सर्वमपि तस्मादेव भवति हिरण्यगर्भादेव जडप्रपञ्चस्यापि सृष्टिः भवति अनन्तरं चैतन्यस्य प्रतिफलनं हिरण्यगर्भे अपि वर्तते अस्मासु अपि वर्तते हिरण्यगर्भे वर्तते ईश्वरे वर्तते अस्मासु अपि वर्तते चैतन्यस्य प्रतिफलनं सामान्यरूपेण सर्वेषु वर्तते अत एव वयं तत्त्वमसि इति वदामः तत् अन्यः विषयः एवं निर्गुणब्रह्म इति स्वयं प्रकाशरूपं निरुपाधिकम् इति तदेव पुरुषोत्तम इति शब्देन ज्ञातव्यम् अत्र चतुर्दशाध्यायेन सह का सङ्गतिः सङ्गतिः इत्युक्ते लिङ्क् चतुर्दशाध्याये वयं गुणान् दृष्टवन्तः त्रयः गुणाः सन्ति गुणेभ्यः मनुष्यः गुणातीतः भवति चेत् सः ब्रह्मभावं प्राप्नोति इत्यपि श्रुतम् तस्य उपायः कः इत्युक्ते तत्र श्रीकृष्णः किम् उक्तवान् मां च यो अव्यभिचारेण भक्तियोगेन सेवते इत्यादिकम् उक्तं खलु कथम् एतत् करणीयम् अनुसन्धानं ब्रह्मानुसन्धानम् इति अन्तिमश्लोके उक्तम् ब्रह्मानुसन्धानं कथं करणीयम् इति अस्मिन् अध्याये विषयः ब्रह्मानुसन्धानं करणीयम् इति अन्तिमश्लोके वर्तते मधुसूदन आचार्याः लिखन्ति तस्य श्लोकस्य वृत्तिरूपेण अयम् अध्यायः आरभ्यते इति मधुसूदनाचार्याः लिखन्ति अन्तिमश्लोके ब्रह्मानुसन्धानं करणीयमिति वर्तते खलु ब्रह्मानुसन्धानमिति शङ्करानन्द व्याख्यायां शब्दः श्लोके नास्ति परन्तु तत्र अनुसन्धानं कथं करणीयमिति अस्मिन् अध्याये उक्तमिति तत्र सङ्गतिः इत्युक्ते लिङ्क् प्रथमाध्यायस्य द्वितीयाध्यायस्य मध्ये लिङ्क् भवितव्यं लिङ्क् एव सङ्गतिः इति वदन्ति एवमेव चतुर्दशाध्यायस्य पञ्चदशाध्यायस्य च मध्ये लिङ्क् किम् इति ज्ञातव्यं खलु लिङ्क् कृते एव सङ्गतिः इति वदामः एवम् अयम् अध्यायः बहुभिः पठ्यते अनेकैः पठ्यते कुत्र पश्यामः इत्युक्ते मुख्यतः वयं यदि ऋषिकेश इत्यादि स्थलेषु तत्र अनेके तत्र आश्रमाः सन्ति खलु तत्र आश्रमेषु वयं गच्छामः चेत् आश्रमेषु भोजनात् प्राक् भोजनसन्दर्भे भोजनं तत्र परिवेशितं भवति तत्र खादनात् प्राक् इमम् अध्यायं पठित्वा अनन्तरमेव पठनानन्तरमेव वयं तत्र भोजनं स्वीकुर्मः एवं भवति तत्र सामान्यतः तत्र शास्त्रप्रकारेण किं करणीयम् इत्युक्ते प्राणाय स्वाहा अपानाय स्वाहा इत्यादिकं वैश्वानराग्नि अस्मासु सर्वेषु भूतेषु वैश्वानराग्निः इति वर्तते खलु विश्वेषु जनेषु नृषु यः अग्निः वर्तते सः अग्निः वैश्वानराग्निः इति वैश्वानराग्नौ वयम् आहुतिः ददामः प्राणाय स्वाहा अपानाय स्वाहा इति एवं तत्र भावना वर्तते तदेव सा एव भावना अत्र अस्मिन् अध्यायेपि वयं पश्यामः द्रक्ष्यामः अग्रे गत्वा द्रक्ष्यामः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः इत्ययं श्लोकः वर्तते तस्मिन् श्लोके वयम् एतदेव पश्यामः अतः अयम् अध्यायः पारायणाध्यायः इत्यपि वक्तुं शक्नुमः पारायणाध्यायः भोजनात् प्राक् पठ्यते बहुभिः जनैः एवम् अत्र अस्य अध्यायस्य किं निमित्तम् अथवा कारणं किम् इत्युक्ते शङ्कराचार्याः लिखन्ति वृक्षरूपकल्पनया वैराग्यहेतोः इति लिखन्ति ते वृक्षरूपकल्पनया वैराग्यहेतोः इति तत्र अस्मिन्
तत्र नास्ति। वैराग्यम् उत्पादयितुमिति वृक्षरूपकल्पना क्रियते। संसारः इति वयं जानीमः। संसारः इत्युक्ते किं? मनुष्यः जायते म्रियते तदेव संसरणम् इति। संसरणम् इत्युक्ते मूविङ्ग् इन् दट् व्हील् आफ् बर्त् अण्ड् डेत्। सो संसरणं स एव संसारः इति। संसारः संसारं वर्णयितुं काचित् कल्पना आश्रियते। आचार्याः किं कुर्वन्ति इत्युक्ते वस्तुतत्त्वं बोधयितुं कामपि कल्पनां स्वीकुर्वन्ति। अत्र संसारः कीदृशः? संसार कीदृशः इत्युक्ते वृक्षरूपकल्पनां कृतवन्तः। वृक्षरूपकल्पनां कृतवन्तः। कथम् इत्युक्ते तत्र मूलं किमिति वयं न जानीमः। संसारस्य मूलं किमिति न जानीमः। अज्ञानम् अव्यक्तमिति वदामः खलु। अत एव ऊर्ध्वमूलमिति उक्तं वृक्षरूपकल्पना। परन्तु वयम् अस्माकं बुद्धिः वर्तते। पञ्चभूतानि पञ्चभूतानां विकाररूपेण अस्माकं शरीरस्य अवयवाः अनेके अवयवाः सन्ति। प्राणः वर्तते। एवमेव इन्द्रियाणि सन्ति। इत्यादीनि सर्वाणि वर्णयितुं कथं कीदृशी कल्पना कृता इत्युक्ते वृक्षरूपकल्पना कृता। वृक्षस्य मूलं वयं न जानीमः। अत एव वृक्षस्य मूलं तत्र उपरि अव्यक्तम् ऊर्ध्वं वर्तते इति उक्तम्। अनन्तरं च बुद्धिः एव स्कन्धः। बुद्धिः एव तस्य स्कन्धः। वृक्षस्य स्कन्धः वर्तते खलु, ट्रङ्क् इति वदामः। किं तत् इत्युक्ते बुद्धिरेव। बुद्धिः तस्मादेव मनः इन्द्रियाणि सर्वाणि प्रवर्तन्ते खलु। एवम् इन्द्रियाणि सर्वाण्यपि वृक्षेषु कुत्रचित् कोटराः सन्ति। कोटर कोटर इत्युक्ते द हालो आफ् ए ट्री इति वदामः खलु, कोटरः इति। तत्र इन्द्रियाणि एवं वर्तन्ते। बुद्धिस्कन्धमये किं शाखाः भवन्ति, पुष्पाणि सन्ति, फलानि सन्ति। किं तत् फलम् इत्युक्ते वयं किमपि कर्म कुर्मः, कर्मणः फलम् अत्र भोक्तुम् अत्र वयं वसामः। नीडाः सन्ति। नीडाः इत्युक्ते नेस्ट्स्, NEST, नेस्ट् इति वदामः खलु। नीडः इत्युक्ते नेस्ट् इति। तत्र नीडाः सन्ति। तत्र किमपि उत्तमं कर्म कृतं चेत् अस्माभिः उत्तमं नीडं प्राप्नुमः। उत्तमं नीडम् इत्युक्ते वेरी नैस् नेस्ट् वेर् all good food is available, all comforts are available. अथवा वयम् उत्तमं कर्म न कुर्मः, अधमं कर्म कुर्मः चेत् तत्र पशुयोनिं वा किमपि सूकरयोनिं वा प्राप्नुमः। तत्रापि नीडः वर्तते। तत्रापि नीडः इत्युक्ते तत्र स्थानं वर्तते। नीडः इत्युक्ते अत्र स्थानम् इति स्वीकर्तुं शक्नुमः। तत्रापि किमपि भोजनं लभ्यते तत्र। एवम् अस्माकं संसारस्य वर्णनार्थं वृक्षरूपकल्पना अत्र कृता। वृक्षाः, वृक्षशब्दस्य अर्थः अपि वृष्यते इति। वृक्षः इति वृष्यते मीन्स् अर्थात् वृश्यनं मीन्स् छेदनं। वृश्चनं मीन्स् छेदनम् इत्युक्ते टेक् परशुं स्वीकृत्य वृक्षस्य छेदनं कुर्वन्ति खलु। परशु इत्युक्ते एक्स् स्वीकृत्य वृक्षस्य छेदनं कुर्वन्ति। छिद्यते, वृश्यते इति वृक्षः। दट् विच् केन् बि कट् आफ्। द वेरि मीनिङ्ग् आफ् वृक्ष इति शब्दस्य अर्थः एव एवं वर्तते। वृक्षः इत्युक्ते वृश्यते इति वृक्षः, दट् विच् केन् बि कट् आफ् इति। तत् शाश्वतं नास्ति इति तत्र दर्शितं वृक्षशब्देन। वृक्षरूपकल्पना अत्र अस्मिन् अध्याये कृता। न केवलम् अस्माकं संस्कृत्याम्, अपि तु यूरोपीयदेशेषु अपि यूरोपीयसंस्कृतिं पश्यामः चेत् तत्रापि तेषां मतग्रन्थेषु अपि वृक्षरूपकल्पना वर्तते। तत्रापि किं वर्तते, यदि बैबल् स्वीकुर्मः चेत् तत्रापि कश्चित् वृक्षः वर्तते। तस्य वृक्षस्य फलं न खादनीयमिति भगवान् वदति। आडम् ईव् इति द्वौ वर्तते खलु युगलं। तत्र तौ प्रति वदति किं तत्र फलम्, अस्य वृक्षस्य फलं न खादनीयमिति। वृक्षस्य फलं नाम किं? कर्म फलं न खादनीयम् इत्येव तत्रापि अर्थः। परन्तु ते अन्यथा भावयन्ति। ते वेदान्तदृष्ट्या तेषां मतग्रन्थान् न पठन्ति। इदमिदानीं किं क्रियते इत्युक्ते, किं जायमानः अस्ति इत्युक्ते, अस्माकं वेदान्तपण्डिताः तेषां ग्रन्थानाम् अध्ययनं कृत्वा वेदान्तदृष्ट्या तेषां ग्रन्थानां व्याख्यानं कुर्वन्तः सन्ति। मुख्यतः
द ऑटोबायोग्राफी ऑफ ए योगी इति ग्रन्थः वर्तते खलु। तस्य नाम किं, सः आचार्यः, तस्य परम्परायां ये जनाः आगताः ते इदानीं पाश्चात्यग्रन्थानां वेदान्तदृष्ट्या तत्र व्याख्यानं कुर्वन्तः सन्ति। महान् प्रभावः अपि वर्तते, बहवः जनाः प्रभाविताः अपि सन्ति। कथं, कस्मात् कारणात् इत्युक्ते किमपि तत्र मीनिङ्ग् द्रष्टुं शक्नुमः इति। एवं तत्रापि कर्मफलं न खादनीयम् इति अत्र विषयः। एवं अस्य अध्यायस्य अस्माकं ग्रन्थेऽपि गीतायामपि एवमेव श्रीकृष्णः वदति खलु, कर्म किं तत्र कर्मफलभोक्ता मा भूः, मा कर्म फलहेतुर्भूः इति। कर्मफलहेतुः इत्युक्ते जन्म इव, मा कर्मफलहेतुर्भूः इति। कर्मफलहेतुर्मा भूः इत्युक्ते कर्मफलं न स्वीकुरु इति, निष्कामकर्म कुरु इत्येव तत्र उपदेशः आसीत् खलु। एवम् अत्र अस्मिन् अध्याये यदि वयं पश्यामः चेत् अध्यायस्य स्ट्रक्चर् अथवा निर्माणं कथमस्ति इत्युक्ते, प्रथम श्लोकचतुष्टये प्रथमश्लोकादारभ्य चतुर्थश्लोकपर्यन्तं संसारवृक्षस्य वर्णनं क्रियते। संसारवृक्षस्य छेदनात् एव मोक्षः इति। संसारवृक्षं न भवान् छेदनं न करोति तावत्पर्यन्तं, यावत्पर्यन्तं भवान् वृक्षस्य छेदनं न करोति तावत्पर्यन्तं मोक्षप्राप्तिः नास्ति इत्येव अत्र विषयः। अनन्तरश्लोकेषु अन्तिमश्लोकपर्यन्तम् अत्यन्तं लघु अध्यायः, 20 श्लोकाः एव सन्ति। अत्र पञ्चमश्लोकादारभ्य 20तमश्लोकपर्यन्तं कथं संसारवृक्षः छेत्तव्यः इत्येव वर्णनं वर्तते। कथम् अस्माभिः आत्मानुसन्धानं कथं करणीयं, संसारवृक्षस्य वृक्षमधिकृत्य कथम् अस्माभिः चिन्तनीयम् इत्येव तत्र सर्वमपि वर्णितं। संसारवृक्षं नाम किं, कथं छेत्तव्यः, वृक्षः नाम कः, कथं छेत्तव्यः इति तत्र विषयः अस्मिन् अध्याये। इदानीं वयं प्रथमं श्लोकं प्रविशामः। श्रीनिवास कृपया पठतु। आचार्य। अथ पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्यं वेद स वेदवित्। यस्तं वेद स वेदवित्। उत्तमम्। अत्र पश्यामः, पदविभागं पश्यामः। ऊर्ध्वमूलम् इति एकः शब्दः, ऊर्ध्वमूलम्, अधः शाखम् इति समासः, अश्वत्थम् इति शब्दः, प्राहुः अव्ययम्। अश्वत्थम् ऊर्ध्वमूलम् अधशाखं वर्तते। अश्वत्थम्, अश्वत्थवृक्षः इति वयं वृक्षं जानीमः। अश्वत्थवृक्षः वर्तते, ऊर्ध्वमूलम् अधशाखं वर्तते। तं वृक्षम् अव्ययम् इति जनाः प्राहुः। अव्ययम् इति पण्डिताः प्राहुः। छन्दांसि यस्य पर्णानि, यस्य वृक्षस्य पर्णानि, पर्णानि इत्युक्ते लीव्स्, पर्णानि छन्दांसि एव। छन्दः इत्युक्ते वेदः, छन्दांसि इत्युक्ते वेदाः, ऋग्यजुस्साम सर्ववेदाः सन्ति खलु। वेदाः एव तस्य छन्दां, पर्णानि इव। पर्णानि सर्वाणि, न केवलं चत्वारि पर्णानि सन्ति, परन्तु सहस्रशः पर्णानि भवन्ति। परन्तु पर्णानि तत्र केन उपमितानि इत्युक्ते वेदेन सह उपमितानि। वेदाः सर्वेपि पर्णानि इव वर्तन्ते इति। वेदाः इत्युक्ते अनन्ताः वेदाः इति वदामः खलु। वेदाः इत्युक्ते वेदवाक्यमपि वेदः एव। अनेकानि वेदवाक्यानि सन्ति, सहस्रशः वेदवाक्यानि सन्ति, सहस्रशः उपनिषद्वाक्यानि सन्ति। एवं सर्वाणि वाक्यानि अपि वेदाः इत्येव। अत एव छन्दांसि सर्वाण्यपि पर्णानि इव। यः तं वेद सः वेदवित्। यः तम् इत्युक्ते तं वृक्षं वेद, समस्तं वृक्षस्य तत्त्वं ज्ञात्वा, वृक्षं छित्त्वा स्वरूपं जानाति। वृक्षस्य छेदनेन किं भवति, वृक्षस्य छेदनं कथं करणीयम् इत्यपि वदति। वृक्षस्य छेदनेन
स्वरूपं जानाति। स्वरूपं किम् इत्युक्ते परमात्मा एव तव स्वरूपम् इति। अहं ब्रह्मास्मि इति, अहं ब्रह्मास्मि इति न, अयमात्मा ब्रह्म इति वाक्यस्य व्याख्या अनुवादरूपेण अन्तिमः श्लोकः आसीत् खलु, चतुर्दशाध्यायस्य अन्तिमश्लोकः। किम् तत्र महावाक्यस्य अयमात्मा ब्रह्म इति महावाक्यः अस्ति खलु, तस्य अनुवादरूपेण एव श्लोकः आसीत्। ब्रह्मणो हि प्रतिष्ठाहम्। प्रतिष्ठा इति शब्दस्य अर्थः कः? प्रत्यगात्मा इति। प्रत्यगात्मा एव परमात्मा इति तत्र अस्माभिः पठिता। अर्थः कः? प्रत्यगात्मा एव परमात्मा इति अत्र विषयः। अत्र किम् अस्माभिः ज्ञातव्यः इति। अस्माभिः तत् मम स्वरूपं किम् इति ज्ञातव्यम्। तदेव अस्मिन् अध्याये अपि। तदेव अस्मिन् अध्याये वृक्षस्य छेदनेन किं भवति? इदं शरीरम् अहं नास्मि, शरीरेन्द्रियसङ्घातः अहं नास्मि इति अहं बुद्धिः तत्र अपगच्छति। अहं बुद्धिः अत्र अपगच्छति। मम स्वरूपं किम् इति ज्ञातं भवति। तदेव अत्र विषयः। इदानीं श्लोकं पश्यामः। ऊर्ध्वमूलम्। यथा मया इदानीमेव उक्तम्, ऊर्ध्वम् इत्युक्ते सामान्यतः वयं किं चिन्तयामः? ऊर्ध्वम् इत्युक्ते किमपि कुत्रचित् आकाशे इति चिन्तयामः। आकाशे इति न, अनसीन् अननोन् इत्येव। ऊर्ध्वम् इत्युक्ते उत्कृष्टम्। उत्कृष्टम्। अत्र शङ्कराचार्याणां भाष्यं किञ्चित् द्रष्टव्यमत्र। वयं पश्यामः चेत् ऊर्ध्वम् कस्मात् कारणात् ऊर्ध्वम् इत्युक्ते कालतः सूक्ष्मत्वात् ऊर्ध्वम्। कालतः सूक्ष्मत्वात्। वयं सर्वेपि कालेन सीमिताः। कालेन सीमिताः। त्रयः तत्र किं परिच्छेदकाः सन्ति खलु। देशतः परिच्छेदः, कालतः परिच्छेदः, वस्तुतः परिच्छेदः इति त्रयः परिच्छेदाः सन्ति। We are delimited by time, by space and by being a particular entity. एवं त्रयः परिच्छेदाः सन्ति। एवं एतादृशपरिच्छेदाः तत्र परब्रह्मणि न सन्ति। एवं ऊर्ध्वमूलं कालतः सूक्ष्मत्वात्। सूक्ष्मत्वात् इस् मोर् सटल् इति। कालतः सूक्ष्मत्वात्। अनन्तरं किं लिखन्ति? कालतः कारणत्वात्, नित्यत्वात्, महत्त्वाच्च इति लिखन्ति। कारणत्वात् सर्वेषां भूतानां कारणं किम् इत्युक्ते मायावच्छिन्नं चैतन्यमेव। तदेवमेव नित्यत्वात्। नित्यं नित्यं तत्रापि कीदृशं नित्यम् इति अग्रे वक्ष्यति शङ्कराचार्याः। उच्यते ऊर्ध्वम् उच्यते ब्रह्म अव्यक्तं मायाशक्तिमत् इति। अत्र परं ब्रह्म विषयेन ऊर्ध्वमूलमधः शाखम् इत्यत्र मूलं किम् इति शब्दस्य मूलम् इति शब्दस्य अर्थः कः इत्युक्ते परमात्मा इति न। साक्षात् परमात्मा। परमात्मा साक्षात् कारणं न भवति। साक्षात् कारणं किम् इत्युक्ते माया एव साक्षात् कारणं। माया परिणामवादः इति अस्माकं सिद्धान्तः। माया परिणामवादः ब्रह्म विवर्तवादः इति वेदान्ताचार्याः वदन्ति। ब्रह्म विवर्तवादः इत्युक्ते रज्जुः सर्प इव दृश्यते। माया परिणामवादः इत्युक्ते मायायाः कारणादेव माया इत्युक्ते अव्यक्तमेव। अव्यक्तादेव व्यक्तप्रपञ्चम् आगतं खलु। व्यक्तप्रपञ्चः आगतः। व्यक्तप्रपञ्चः अपि यथा माया इत्युक्ते अस्ति वा नास्ति वा इति न ज्ञातुं न शक्नुमः। सम्पूर्णतः नास्ति इति न वक्तुं शक्यते। वस्तुतः अस्ति इत्यपि वक्तुं न शक्यते। अत एव अस्ति वा नास्ति वा इति अस्ति नास्ति विचिकित्सा हेतुः इति तत्र वदन्ति। अस्ति वा नास्ति वा इति न वक्तुं शक्नुमः। सदसद्भ्याम् अनिर्वचनीयम् इति वेदान्तसार ग्रन्थे वर्तते। सदानन्दकृतं ग्रन्थः वर्तते खलु वेदान्तसारः इति। सदसद्भ्याम् अनिर्वचनीयं। सत् इति वक्तुं न शक्नुमः, असत् इत्यपि न वक्तुं शक्नुमः। पूर्वाध्यायेषु अपि एवमेव अस्माभिः दृष्टः। एवं ऊर्ध्वं सूक्ष्मत्वात्, कारणत्वात्, नित्यत्वात्, महत्त्वात्, एवं अव्यक्तब्रह्म। अव्यक्तं ब्रह्म इत्युक्ते ब्रह्म अव्यक्तं मायाशक्तिमत् इत्युक्ते मायावच्छिन्नं चैतन्यम् अर्थात् ईश्वरः। ईश्वरः एव तत्र मूलम् इति। साक्षात् मूलम्। तस्यापि कारणं किमिति स्वीकुर्मः चेत् परं ब्रह्म भवति। परं ब्रह्म अपि मूल साक्षात् कारणं न भवति, परन्तु किं परोक्षतया परोक्षतया इति न, साक्षात् परम्परया कारणमिति वक्तुं परम्परया इत्यपि न वक्तुं शक्नुमः। साक्षात् कारणम् ईश्वरः एव। ईश्वरस्य कारणं किम् इत्युक्ते मायावशात् मायावच्छिन्नं चैतन्यम् ईश्वरः। एवम् अधःशाखम् ऊर्ध्वमूलं। मूलं मूल इति शब्दस्य
बीजमिति स्वीकरणीयं। मूलम् इत्युक्ते बीजः इति। अधशाखं, शाखाः के काः इत्युक्ते, शाखा स्त्रीलिङ्गशब्दः खलु। शाखाः काः अत्र इत्युक्ते महत्, अहङ्कार, तन्मात्रादीनि इति अत्र व्याख्यायां लिखन्ति। तत्र व्याख्यायां किमस्ति? अधशाखः संसारवृक्षस्य महद् अहङ्कार तन्मात्रादयः शाखाः इव अस्य भवन्ति इति अधशाखः। अधशाखः इत्युक्ते शाखाः अधः भवन्ति इति अधशाखः वृक्षः इति। ऊर्ध्वमूलम् अधशाखम्, अधशाखम् अश्वत्थं प्राहुरव्ययम् इत्यत्र अश्वत्थः इति पुंलिङ्गशब्दः। अश्वत्थम् अव्ययम् प्राहुः इति अश्वत्थ इति शब्दः द्वितीया एकवचने वर्तते। एवमेव ऊर्ध्वमूलः वृक्षः, अधशाखः वृक्षः इति पुंलिङ्गशब्दाः एव। ऊर्ध्वमूलः, अधशाखः, अश्वत्थः। तम् प्राहुः अव्ययम् प्राहुः इत्युक्ते किम्? ऊर्ध्वमूलः अव्ययः, अधशाखः अव्ययः, अश्वत्थः अव्ययः इति स्वीकरणीयः। द्वितीया विभक्तौ वक्तव्यं चेत् ऊर्ध्वमूलम् अधशाखं वृक्षम् अश्वत्थं वृक्षम् अव्ययम् इति पण्डिताः प्राहुः वदन्ति इति अत्र विषयः। अत्र अधशाखं नाम शाखाः काः इत्युक्ते किं महदहङ्कार तन्मात्रादयः शाखाः इव अस्य अधः भवन्ति इति अधशाखः वृक्षः। एवमेव तम् अधशाखं शङ्कराचार्याः अपि तत्र अस्माकं साहाय्यं कुर्वन्ति, तत्र विग्रहवाक्यमपि लिखित्वा तम् अधशाखम्। अनन्तरं च अश्वत्थशब्दस्य अर्थः कः? पूर्वमपि अस्माभिः दृष्टः। न श्वः तिष्ठति इति अश्वत्थः। गृहस्थः वत्, गृहस्थः गृहे स्थितः इति गृहस्थः। श्वस्थः इत्युक्ते श्वत्थः अथवा श्वस्थः इत्युक्ते श्वः वर्तते इति श्वत्थः। न श्वः तिष्ठति इति अश्वत्थः। श्वः प्रभाते भविष्यति वा न वा इति न जानीमः इति। अर्थात् अनित्यम्, अनित्यमित्येव। अर्थात् सम्पूर्णतया अनित्यः इति अश्वत्थः। प्राहुः अव्ययम्। कीदृशः आश्चर्यस्य विषयः? अयं वृक्षः अनित्यः वृक्षः, परन्तु अव्ययम् इति प्राहुः। अव्ययम् इत्युक्ते यत्र क्षरः एव क्षरो भावः एव न भवति, किं तत्र न व्येति इति अव्ययं खलु, न क्षरति इति अव्ययम्। तत्र कान्ट्रडिक्षन् इव दृश्यते। तदेव वयम् आङ्ग्लभाषायाम् आक्सिमोरान् इति वदामः। आक्सिमोरान् इत्युक्ते कान्ट्रडिक्षन्, विरोधाभास अलङ्कारः इति वदामः। एवं तत्र विरुद्धशब्दाः इव पश्यामः। अव्ययम् अश्वत्थम्, अश्वत्थम् इत्युक्ते न श्वः तिष्ठति इति अव्ययम्, परन्तु अव्ययं न श्वः तिष्ठति इति अश्वत्थः। सारी, न श्वः तिष्ठति इति अश्वत्थः। अव्ययम् इत्युक्ते न व्येति इति अव्ययम्। द्वयोः महान् भेदः वर्तते, परन्तु तथापि अश्वत्थम् एव अव्ययम् इति प्राहुः इति। अश्वत्थं कथं भवति इत्युक्ते ज्ञानेन यदा वृक्षः छिद्यते तदा वृक्षः अश्वत्थः भवति। ज्ञानेन साधकः यदा संसारवृक्षं छिनत्ति तदानीं अश्वत्थः भविष्यति। यदा ज्ञानेन न छिनत्ति चेत्, ज्ञानेन न छिनत्ति चेत् वृक्षः अव्ययमेव भवति इति। If you break, it is अश्वत्थ. If you don't break, it is अव्यय। इत्येवमेव ज्ञातव्यम्। शुद्धब्रह्म इति न कर्मभिः इति अनन्तरम् आगच्छति। यदि ज्ञानेन वयं छेदनं कुर्मः, वृक्षस्य छेदनं कुर्मः, तदा अश्वत्थमेव भवति इति। अश्वत्थं प्राहुः अव्ययं, संसारवृक्षः अव्ययः। अव्ययशब्दस्य अर्थः कः? यद्यपि ज्ञानेन भेद्यः, तथापि यावत्पर्यन्तम् अज्ञानं वर्तते तावत्पर्यन्तम् अव्ययमेव वर्तते। यदा ज्ञानेन तत्र वृक्षस्य छेदनं भवति तदा अश्वत्थः भवति। अनन्तरं किं? छन्दांसि तत्रापि द्रष्टव्यं। छन्दांसि इत्युक्ते वेदाः खलु। छन्दांसि यस्य पर्णानि इत्युक्ते लीव्स् खलु। तत्र किं कुर्वन्ति? छन्दः इति शब्दस्य अर्थः कः? छादनात् छन्दः इति। तत्र शङ्कराचार्याणां भाष्यं पश्यामः चेत् क्षणप्रध्वंसिनं न श्वोऽपि स्थाता इति अश्वत्थः। क्षणप्रध्वंसिनम् अश्वत्थं प्राहुः अव्ययम्।
अव्ययमिति कस्मात् कारणात् वदन्ति इत्युक्ते संसारमायायाः अनादिकालप्रवृत्तत्वात् इति। अनादिकालादारभ्य संसारः आगतः। इदम् अहम् इदानीम् अत्र उपविशामि इत्युक्ते अनादिकालादारभ्य अयं जीवः आसीदेव, ज्ञानं न प्राप्तं, स एव विषयः। अनादिकालादारभ्य अहमत्र जन्मान्तरं जन्मान्तरं पुनः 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 जन्मान्तरं प्राप्य इदानीम् अत्र उपविशामि, इदानीं भगवद्गीतां पठामि इति। सो एवं अस्य विषयः अव्ययं संसारमायायाः अनादिकालप्रवृत्तत्वात्। मायायाः आदिः कदा इत्युक्ते ब्रह्म यथा तत्र किम् अनादिः, एवमेव माया अपि अनादिः अस्माभिः दृष्टम्। परन्तु ब्रह्म अनन्तमपि, माया शान्ता, माया अन्तं भवति, माया अन्तं भवति। माया ब्रह्म इत्युक्ते अनादि अनन्तं, माया अनादि अनादित्वं वर्तते, परन्तु अन्तः वर्तते तस्य, शान्ता। अतः यदा कदा कदा अन्तं भवति इत्युक्ते ज्ञानेन अन्तं भवति। वयं सर्वे इदानीं तत्र वसामः इति उक्तं चेत् वयं सर्वे अज्ञानिनः एतावत्पर्यन्तं ज्ञानं न प्राप्तम्, अनादिकालादारभ्य ज्ञानं न प्राप्तवन्तः इत्येव अत्र अर्थः। अनन्तरं छन्दांसि, छन्दांसि किं छादनात् ऋग्यजुस्सामलक्षणानि, ऋग्यजुस्साम इति तस्मिन् काले प्रायः ऋग्यजुस्साम इत्येव स्वीकृतमासीत्। ऋग्यजुस्साम अथर्ववेदः स्वीकर्तुं शक्नुमः। यस्य संसारवृक्षस्य पर्णानि इव पर्णानि। अनन्तरं लिखन्ति वृक्षस्य परिरक्षणार्थानि इति। परिरक्षण वृक्षस्य पर्णानि किं कुर्वन्ति, वयम् इदानीन्तनकाले जानीमः, पर्णानि सन्ति, पर्णेभ्यः एव किमपि फोटोसिन्थसिस् इति भवति, फोटोसिन्थसिस् कारणेन एव वृक्षः शक्तिं प्राप्नोति इति वयम् इदानीं जानीमः। परन्तु वृक्षस्य परिरक्षणार्थानि इति सामान्यरूपेण, यदि पर्णानि न सन्ति चेत् वृक्षः नश्यति इति सामान्यरूपेण सर्वे जनाः जानन्ति स्म। वृक्षस्य परिरक्षणार्थानि कर्म कथं कथं संसारवृक्षस्य तत्र अन्वयः क्रियते इत्युक्ते तथा वेदाः संसारवृक्षपरिरक्षणार्थाः, संसारवृक्षस्य परिरक्षणार्थमेव एते वेदाः सन्ति इति। संसारवृक्षस्य छेदनं करणीयम्, परन्तु वेदाः किं कुर्वन्ति, संसारवृक्षस्य परिरक्षणं कुर्वन्ति। तदेव शङ्कराचार्याः वदन्ति, यद्यपि संसारवृक्षस्य छेदनं करणीयं तथापि संसारवृक्षस्य परिरक्षणं कुर्वन्ति इति। परिरक्षणमपि करणीयमेव। परिरक्षणं कस्मात् कारणात् इत्युक्ते अहं वदिष्यामि। यथा वृक्षस्य परिरक्षणार्थानि पर्णानि, तथा वेदाः संसारवृक्षपरिरक्षणार्थाः। धर्म अधर्म तत् हेतु फल प्रदर्शनार्थत्वात् इति ते वदन्ति। धर्मः कः, अधर्मः कः, कर्तव्यं किं कर्तव्यं किं न कर्तव्यं, किं निषिद्धं किं तत्र शास्त्रबद्धम् इति वदन्ति। न केवलं तत् विविधानि कर्माणि वर्णयति, विविधानि कर्माणि वर्णयन्ति। तत्र अन्ये व्याख्याकाराः लिखितवन्तः। यथा अन्ये व्याख्याकाराः इत्युक्ते शङ्करानन्दव्याख्यायां वा मधुसूदनव्याख्यायां वा तत्र विस्तरेण अस्मिन् विषये उक्तमस्ति। किम् इत्युक्ते वृक्षस्य परिरक्षणं न करणीयं, वृक्षस्य छेदनं करणीयं। परन्तु वृक्षस्य परिरक्षणं कथं कुर्वन्ति इत्युक्ते मनुष्यान् सन्मार्गे स्थापयन्ति। प्रप्रथमं मनुष्याः मनुष्याः इत्युक्ते यदि धर्मशास्त्रं नास्ति चेत् अयं धर्मः अयम् अधर्मः इति न वक्ता अस्ति चेत्, इति वक्तुं वक्ता नास्ति चेत् मनुष्याः सर्वे पशवः इव प्रवर्तन्ते। अतः एव मनुष्यान् सन्मार्गे स्थापयितुं वेदाः अपेक्षिताः एव। मनुष्यान् सन्मार्गे एवं करणीयम् एवं न करणीयम् इति विधिनिषेधात्मकं तत्र भवितव्यमेव। अनन्तरं किं, शास्त्रीयं कर्म निषिद्धं कर्म। न केवलं तत् काम्यकर्माणि अपि वदन्ति वेदाः। काम्यकर्माणि एवं करोति चेत् भवान् तत्र स्वर्गलोकं गच्छति, अन्यं लोकं प्राप्नोषि त्वम् इत्येवं किम् अर्थवादाः इति वदामः खलु। अनेके अर्थवादाः सन्ति। तेषां विषये वेदवादरताः पार्थः नान्यदस्ति इति वादिनः इति पूर्वं शङ्कराचार्यैः न श्रीकृष्णेन अपि उक्तमासीत् खलु। श्रीकृष्णः
वेदवादरताः इति सर्वमपि तत्र सर्वाणि सुखानि तत्र स्वर्गे एव सन्ति। किम् आत्मानं तस्य अपेक्षा का इति चिन्तयन्ति। एवं बहूनां सामान्यजनानां कृते वेदाः उपयुक्ताः एव। कस्मात् कारणात् इत्युक्ते सन्मार्गे स्थापयन्ति इति कारणात्। परन्तु साधकेन किं करणीयम्? साधकेन चित्तशुद्धिं प्राप्य कर्माणि कृत्वा एव चित्तशुद्धिं प्राप्य, चित्तशुद्ध्यर्थमपि कर्माणि तत्र वेदाः एव वदन्ति। वेदाः बहूनां कृते बहून् विषयान् वदन्ति। यदि कश्चित् सामान्यजनः पशुतुल्यः अस्ति चेत् तं प्रति किं वदति? उत्तमानि कर्माणि कुरु इति वदति। अनन्तरं च किञ्चित् काम्यकर्माणि अपि वदति। तत्रापि काम्यकर्मसु अपि किं वदन्ति? तत्र काम्यकर्माणि त्यक्त्वा पुनः किञ्चिदिव निष्कामकर्म कुरु इत्यपि वेदाः एव वदन्ति। परन्तु अनेके जनाः तावत्पर्यन्तं न आगच्छन्ति। काम्यकर्मसु एव अत्यन्तं तृप्ताः भवन्ति, तत्रैव स्थगिताः भवन्ति। अत एव संसारवृक्षस्य रक्षणं भवति, संसारवृक्षरक्षणमेव भवति। परन्तु साधकेन किं करणीयं? तत ऊर्ध्वं गन्तव्यम्। काम्यकर्माणि सर्वाणि त्यक्त्वा तत ऊर्ध्वं गन्तव्यम् इत्युक्ते आत्मविचारं कृत्वा तस्य वृक्षस्य छेदनं करणीयम् इत्येव। तत्र किम् आकर्षकानि प्ररोचनवाक्यानि इति तत्र शङ्करानन्दव्याख्यायां वर्तते। शङ्करानन्दव्याख्यामपि एकवारं पठिष्यामि। किम् यस्मात् बीजात् प्ररोचनोक्तिप्रमोहिताः इति। प्ररोचनोक्तिप्रमोहिताः इत्युक्ते प्ररोचन उक्तयः अनेकाः सन्ति। ताभिः प्रमोहिताः जनाः, प्रमोहिताः कामिनः मीमांसकाः बहूनि कर्माणि कृत्वा संसारवृक्षे एव सर्वदा तत्र संसारे एव भ्रमन्ति इति ते लिखन्ति। तत्र स्वर्गे लोके न भयं किञ्चन अस्ति, स्वर्गलोक अमृतत्वं भजन्ते इत्यादि प्ररोचनवाक्यैः गुहयन्ति इति छन्दांसि इति। संसारे दोषजातं बहु वर्तते, परन्तु तत् सर्वं दोषजातं वेदाः गुहयन्ति इत्युक्ते दे हैड् इति व्याख्यायां वर्तते। एवं पर्णानि रक्षणं कुर्वन्ति। साधकेन किं करणीयम् इत्युक्ते उत्तममार्गे प्रविश्य, यथा वेदाः वदन्ति तथा उत्तममार्गे प्रविश्य तदनन्तरम् आत्मविचारः करणीयः इति अत्र विषयः। छन्दांसि यस्य पर्णानि यः तं वेद स वेदवित्। यः साधकः, यः इत्युक्ते यः साधकः यः वेद इत्युक्ते किं वेद? वेदानां सारः कः इति ज्ञातव्यः। वेदानां सारं किम् इत्युक्ते कर्मणाम् अनित्यत्वमेव। कर्मफलस्य अनित्यत्वं। त्वं ब्रह्म इति तत्त्वमसि इति वेदाः वदन्ति खलु, तावत्पर्यन्तं गन्तव्यं। यस्तं वेद स वेदवित्, सः एव मोक्षाय कल्पते। वेदवित् इत्युक्ते वेदं जानाति इति, स एव मोक्षाय कल्पते इति अत्र विषयः। वेदवित् इत्यत्र शङ्करानन्द भाष्ये किं भवति इत्युक्ते वेदवित् कथं भवति इत्युक्ते ते लिखन्ति, यथा बीजः भवति तथैव वृक्षः भवति, तथैव फलमपि भवति। बीजः अत्र कः इत्युक्ते मूलबीजः इत्युक्ते परब्रह्म एव। मूलबीजः परं ब्रह्म एव। परं ब्रह्मस्वरूप वयं सर्वेपि ब्रह्मस्वरूपाः इति ज्ञातव्यम् इति ते वदन्ति। बीजः वस्तुतः माया एव। यद्यपि माया, तथापि मायायाः कारणमपि ब्रह्म वर्तते खलु। तत्र मायायाः स्वरूपं माया इति उपाधि यदि निरस्ता चेत् किम् अवशिष्यते? ब्रह्मैव अवशिष्यते। तदेव अस्माकं स्वरूपम्। अस्माकं स्वरूपमपि ब्रह्मैव इति ज्ञातव्यम् इति ते लिखन्ति। अत्र यस्तं वेद स वेदवित् इत्युक्ते यः तं वेद इत्युक्ते कर्मणाम् अनित्यत्वं यः वेद इति। आत्मस्वरूपं यः वेद स एव वेदवित् इति। यावत्पर्यन्तम् आत्मस्वरूपं न वेत्ति, यद्यपि स वेदान् सर्वान् चतुर्वेदाध्यायी भवति चेदपि स वेदवित् न भवति इति अत्र विषयः। अत्र समयः अपि अतीतः। अत्र कश्चित् प्रश्नः वर्तते वा श्रीनिवास? धन्यवादाः आचार्य। प्रश्नाः न सन्ति। तर्हि विरमामः। हरिः ओं तत्सत्।